श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अद्य माण्डूक्योपनिषदः व्याख्यानं भगवत्पादीयभाष्यमवलम्ब्य क्रियते। इयञ्च उपनिषत् प्रायशः 10 उपनिषत्सु विशिष्टं स्थानं भजते। कुत इत्युक्तौ अस्याम् उपनिषदि जीवब्रह्मणोः स्वरूपं विचार्य तयोरैक्यं प्रतिपाद्यते। जीवब्रह्मैक्य प्रतिपादनाय च जीवस्य स्वरूपं विवेक्तव्यम् इति धिया जीवस्य प्रसिद्ध अवस्थात्रय विचारपुरस्सरं तुरीया अवस्था या च जीवस्य पारमार्थिकं स्वरूपं बोधयति सा विचार्यते। येन च जीवब्रह्मणोः स्वरूपैक्यं वक्तुं शक्येत। 12 मन्त्रेषु विस्तृता इयम् उपनिषत्। अत्र जीवस्य जाग्रत् स्वप्न सुषुप्त्यवस्थात्रयं विचार्य तदपेक्षया तुरीयावस्था विचार्यते। अत्र च परापरब्रह्मणः प्रतीकभूतम् ओंकारं विचार्य सर्वमपि जगत् ओंकारात्मकमेव इत्येतत् सयुक्तिकं प्रतिपाद्यते। तत्रायं प्रथमो मन्त्रः ओमित्येतदक्षरमिदगं सर्वं तस्योपव्याख्यानं भूतं भवद्भविष्यदिति सर्वमोंकार एव यच्चान्यत्रिकालातीतं तदप्योंकार एव। This is the Mandukya Upanishad, which highlights the avasthatraya of jiva, which are experienced in the phenomenal world. That means Jagratavastha, Swapnavastha, Sushuptyavastha. These are all the avasthas are being experienced in the phenomenal status of jiva. While explaining these 3 avasthas, some kind of similarity also is discussed at length here with Onkara, which is having 3 parts, A, U and Ma. These 3 parts forms Onkara. It represents Jagrat, Swapna, Sushupti or Bhuta, Bhavishyad, Vartamana. These are all the 3 kinds of time. Hence, in this Upanishad, Jiva Brahmaikya or monism or absolute oneness
of Chaitanya is explained beyond doubt in 12 mantras. Among these 12 mantras, the first mantra starts like this: Om ityetadaksharamidam sarvam tasyopavyakyanam, etc. Let us go through the explanation or the interpretation of Bhashyakara. Bhashyakara says, Om ityetadaksharamidam sarvam tasyopavyakyanam Vedantartha sarasangraha bhutamidam prakarana chatuštayam Om ityetadaksharam ityadyarabhyate. अस्याः उपनिषदः व्याख्यानं मया गैर्वाण्यामेव क्रियते विशिष्य। वेदान्तार्थ सारसंग्रहभूतमिदं प्रकरणचतुष्टयम्। अस्मिन् प्रकरणचतुष्टयम् इति यदुच्यते तत्र गौडपादकारिकाः अपि उपनिषदः अस्याः व्याख्यारूपाः प्रसिद्धाः सन्ति। तत्र आगमप्रकरणं, वैतथ्यप्रकरणं, अद्वैतप्रकरणं, अलातशान्तिप्रकरणम् इति प्रकरणचतुष्टयं वर्येवर्ति। प्रथमे तावत् आगमप्रकरणे तदेव उच्यते वेदान्तार्थसारसंग्रहभूतमिदं प्रकरणचतुष्टयम् ओमित्येतदक्षरम् इत्यादि आरभ्यते। प्रकरणचतुष्टयस्य आरम्भः अत्र। कैश्चित् आधुनिकैः विद्वद्भिः विधुशेखरभट्टाचार्य प्रभृतिभिः अत्र किञ्चित् विवादः यद्यपि उत्थापितः, परन्तु ते संप्रदाय अनभिज्ञाः, भाष्यकृद्व्याख्यानस्य रहस्य अनभिज्ञाः इत्येतत् तेषां वचोभिरेव ज्ञायते। आस्तां तावत्। अत एव न पृथक् सम्बन्धाभिधेय प्रयोजनानि वक्तव्यानि। अर्थात् शास्त्रस्य यः सम्बन्धः, यदभिधेयं, यः विषयः, प्रयोजनं, सम्बन्धः, अधिकारी इति अनुबन्धचतुष्टयं यदुच्यते तत् वेदान्तशास्त्रस्य यद अनुबन्धचतुष्टयं तदस्याः उपनिषदः अपि तदेव अनुबन्धचतुष्टयम् अत्र अनुवर्तते। अर्थात् विषयः अत्र जीवब्रह्मैक्यमेव विषयः। सम्बन्धः ग्रन्थस्य अस्य विषयस्य प्रतिपाद्यप्रतिपादकभावः सम्बन्धः। प्रयोजनम् इत्युक्तौ यथा वेदान्तशास्त्रे अभिधीयते अनर्थहेतुनिवृत्तिपूर्वक परमानन्दावाप्तिरेव प्रयोजनम्। अधिकारी यस्तावत् तादृश मुमुक्षुः। एवं वेदान्तशास्त्रस्य यत् वेदान्तशास्त्रस्य यत् अनुबन्धचतुष्टयं तदत्रापि तदेव इति न पृथक् सम्बन्ध अभिधेय प्रयोजनानि वक्तव्यानि। कुतः इत्युक्तौ वेदान्तार्थ सारसंग्रहभूतत्वात् प्रकरणचतुष्टयस्य समग्र वेदान्ते यत् प्रतिपाद्यते तस्यैव सारः अत्र प्रकरणचतुष्टये प्रतिपाद्यते इत्यतः वेदान्तशास्त्रस्य यत् अनुबन्धचतुष्टयं तदत्रापि समानमेव। अतः पृथक् न वक्तव्यानि। यान्येव तु वेदान्ते सम्बन्ध अभिधेय प्रयोजनानि तान्येव इह भवितुमर्हन्ति इति स्पष्टं भगवत्पादैः
भाष्ये एव व्याख्यातत्वात् विधुशेखर भट्टाचार्य प्रभृतिभिः गौडपादकारिकारूपेण यद् उपलभ्यते तत्तु पृथगेव भवति, माण्डुक्य सम्बद्धरूपेण न वक्तव्यम्। यतो हि तत्र कारिकासु केषाञ्चित् पदानां साक्षात् विवरणं न दृश्यते, जागरितस्थानः सुषुप्तस्थानः इत्यादि पदानां विवरणं न दृश्यते इति कृत्वा तद्व्याख्यानरूपमिदं न इति आक्षेपं कुर्वन्ति। तत्तु तेषां संप्रदाय अनभिज्ञत्वं वेदान्तरहस्य अनभिज्ञत्वमेव द्योतयति इति नाहं तत्र विस्तरेण वक्तुमुत्सहे। तथापि प्रकरणव्याचिख्यासुना वक्तव्यानि, यद्यपि एवमुच्यते पृथक् न वक्तव्यानि इति यद्यपि उक्तम्, अथापि किञ्चित् स्पष्टप्रतिपत्त्यर्थं प्रकरणचतुष्टयस्यापि व्याख्यानं भगवत्पादैः अत्र क्रियते। प्रकरणचतुष्टयस्यापि व्याख्यानं यदा क्रियते तदर्थं तत्र सम्बन्धाभिधेयप्रयोजनानि वक्तव्यानि इति स्वयमेव उक्त्वा तत्र प्रयोजनवत् साधन अभिव्यञ्जकत्वेन अभिधेयसम्बद्धं शास्त्रं पारम्पर्येण विशिष्ट संबंध अभिधेय प्रयोजनवद् भवति। तत्र प्रयोजनवत् साधन अभिव्यञ्जकत्वेन शास्त्रं प्रयोजनवतः, प्रयोजनम् अस्य अस्ति इति प्रयोजनवत्, प्रयोजनयुक्तस्य यत् साधनं भवति तत्साधनम् अभिव्यनक्ति शास्त्रम्। अतः अभिधेय संबद्धं शास्त्रम्। यद् अभिधेयं नाम विषयः, यत् प्रतिपाद्यं भवति, प्रतिपाद्यस्य प्रतिपादकं शास्त्रं भवति। एवञ्च प्रतिपाद्य प्रतिपादक भावरूपः सम्बन्धः शास्त्रस्य वर्तते। अतः पारंपर्येण विशिष्ट संबंध अभिधेय प्रयोजनवद् भवति। परंपरया अत्र शास्त्रमपि ब्रह्म संबद्धं भवति, अर्थात् प्रयोजनस्य मोक्षस्य समग्र वेदांत शास्त्रस्य प्रयोजनम् इत्युक्तौ मोक्ष एव परमं प्रयोजनं, तस्य साधनमित्युक्तौ ब्रह्मात्मैकत्व विज्ञानं। तादृश ब्रह्मात्मैक विज्ञानस्य साधनस्य जनकं हि शास्त्रम् इति कृत्वा साधनाभिव्यञ्जकं हि शास्त्रम्। अतः इदं शास्त्रमपि परंपरया ब्रह्म संबद्धमेव भवति। अतः अभिधानं विना कथं तत्र जनकत्वं संभवति। अतः ज्ञानजननद्वारा ज्ञानजन्य फलेनापि इदमपि फलवद् भवति, शास्त्रमपि फलवद् भवति इति कृत्वा विशिष्ट संबंध अभिधेय प्रयोजनवद् भवति। किं तत् प्रयोजनम् इति कंठरवेण उच्यते भगवत्पादैः। रोगार्थस्येव रोगनिवृत्तौ स्वस्थता। तत्र रोगार्थः, रोगेण पीडितः कश्चिद् वर्तते, रोगस्य निवृत्तिः औषधादिना क्रियते। औषधादिना रोगनिवृत्त्यनन्तरं किं प्राप्यते, फलत्वेन प्रयोजनत्वेन किं प्राप्यते इत्युक्तौ किमपि अप्राप्तं किमपि न प्राप्यते, परन्तु स्वस्थता। स्वस्थता नाम स्वास्थ्यं प्राप्यते। स्वास्थ्यं नाम किं, स्वस्मिन् स्थितिः स्वस्वरूपेण अवस्थितिरेव, स्वस्वरूप आविर्भाव मात्रं। यथा तद्वदत्रापि दुःखात्मकस्य आत्मनः द्वैत प्रपञ्चोपशमे स्वस्थता अद्वैत भाव प्रयोजनम्। अयं प्रपञ्चः दुःखात्मकः, दुःखात्मके द्वैत प्रपञ्चे पतितः अयमात्मा आत्मानं कर्तृत्वेन भोक्तृत्वेन सुखित्वेन दुःखित्वेन संसारित्वेन इत्यादि अनात्मधर्मानध्यस्य आत्मनि
तादृश भ्रान्तिरूपेण अनर्थेन पीडितः नितरां दुःखम् अनुभवति। तादृशस्य द्वैतस्य उपशमः यदा भवति, द्वैतन्निमित्तीकृत्य आगतस्य दुःखस्यापि उपशमे स्वस्थता भवति। आत्मा स्वस्मिन् स्वयं तिष्ठति। स्वस्मिन् स्वयं तिष्ठति इत्यस्य कोऽर्थः? आत्मा स्वरूपम् अवगच्छति, स्वरूपेण तिष्ठति इत्यर्थः। स एव अद्वैतभावः, तदेव प्रयोजनम्। द्वैतप्रपञ्चस्य अविद्याकृतत्वात् विद्यया तदुपशमः स्यादिति ब्रह्मविद्याप्रकाशनाय अस्य आरम्भः क्रियते। द्वैतप्रपञ्चस्य अविद्याकृतत्वात् सोऽयं द्वैतप्रपञ्चः। द्वैतप्रपञ्चः इत्यस्य कोऽर्थः? भेदप्रपञ्चः। भिन्नरूपेण यद्भासते, आत्मव्यतिरिक्तरूपेण यद्यद्भासते सः सर्वोऽपि द्वैतप्रपञ्चः। आत्मभिन्नरूपेण भासमानं सर्वमपि नामरूपात्मकं जगत् द्वैतप्रपञ्चः। तस्य उपशमः, तस्य उपशमनं भवति, शान्तिः भवति। अतः तादृशफलं कामयमानः ब्रह्मविद्याप्रकाशनाय अस्य आरम्भः क्रियते। ब्रह्मविद्याप्रकाशनाय अर्थात् अनेन किमुक्तं? सूत्रभाष्ये आरम्भे भगवत्पादैः भाष्ये उक्तम् अस्य अनर्थहेतोः प्रहाणाय आत्मैकत्वविद्या प्रतिपत्तये च सर्वे वेदान्ताः आरभ्यन्ते इति यदुक्तं तदेव अत्रापि पुनरुक्तम्। तदुपशमः स्यात्, द्वैतोपशमः। द्वैतोपशमनेन अनर्थनिवृत्तिः। ब्रह्मविद्याप्रकाशनाय आत्मैकत्वविद्या प्रतिपत्तये इति तत्र उक्तम्। अनयोः तत्र समानता वर्तते इति कृत्वा तदर्थम् अयम् आरम्भः क्रियते। कुतः द्वैतोपशमः? कथं द्वैतम्? अत्र प्रमाणं किम् इत्युक्तौ यत्र हि द्वैतमिव भवति तदितर इतरं पश्यति इति श्रुतिः। यत्र वा अन्यदिव स्यात् तत्र अन्यः अन्यत् पश्येत्, अन्यः अन्यद्विजानीयात्। वस्तुतः द्वैतं नास्ति, द्वैतमिव पश्यति। द्वैतमिव। यत्र वा अन्यदिव, अन्यदिव इव शब्दः यत्र उच्यते प्रायशः तत्र सर्वत्रापि मिथ्यात्वबोधकत्वम् इव शब्दः। अयं पंडितः, अयं पंडित इव, अर्थात् मिथ्यापंडितः इत्यर्थः। इव शब्दे उक्ते सति प्रायशः तत्र मिथ्यात्वरूपो अर्थः अभिव्यक्तो भवति। द्वैतं तत्र वस्तुतो नास्ति, परन्तु द्वैतमिव अन्यन्नास्ति, अन्यदिव। अन्यदिव यदि पश्यति, अन्यो अन्यत्र अन्यत् पश्येत्, अन्यद्विजानीयात्, अन्यत् कल्पयति, अन्यत् पश्यति, अन्यत् जानाति। यत्र त्वस्य सर्वमात्मैवाभूत् तत् केन कं पश्येत्, केन कं विजानीयात् इत्यादि श्रुतिभ्यः अस्य अर्थस्य सिद्धि। वस्तुतः अन्ततो गत्वा परमार्थ ज्ञानात् परं किं भवति? द्वैतस्य उपशमः भवति इत्यत्र प्रमाणं यत्र त्वस्य सर्वम् आत्मैवाभूत्। यत्र यदा अस्य आत्मैव अभूत्, ज्ञानोत्तरं ब्रह्मज्ञानोत्परं आत्मनः अन्यत् किमपि न पश्यति। अन्यदस्ति चेत् पश्येत्, अन्यदेव नास्ति तत् केन कं पश्येत्, केन कं विजानीयात् इति आक्षेपलभ्यो अर्थः कः? न केनापि किमपि पश्यति इत्यर्थः। अर्थात् आत्मभिन्नस्य पदार्थस्य अभावात् आत्मभिन्नं किमपि न पश्यति, यद्यत् पश्यति आत्मत्वेन पश्यति इत्यर्थः। इत्यादि श्रुतिभ्यः अस्य अर्थस्य सिद्धिः। तत्र तावत् ओंकार निर्णयाय प्रथमं प्रकरणम् आगमप्रधानम् आत्मतत्त्वप्रतिपत्त्युपायभूतम्। वेदान्तशास्त्रस्य प्रमेयं यद्भवति आत्मतत्त्वप्रतिपादनमेव, आत्मतत्त्वमेव प्रमेयम्। तस्य प्रतिपादनायैव उपनिषदारब्धा। अत्र प्रथमं प्रकरणम् आगमप्रधानम्। आगमप्रधानम् इत्युक्तौ श्रुतिप्रधानमेव इदम्।
ಆತ್ಮತತ್ವ ಪ್ರತಿಪತ್ಯುಪಾಯಭೂತಂ ಆತ್ಮತತ್ವಸ್ಯ ಆತ್ಮಸ್ವರೂಪಸ್ಯ ಪ್ರತಿಪತ್ತಯೇ ಅರ್ಥ ಆತ್ಮತತ್ವಜ್ಞಾನಾಯ ಸಾಧನಭೂತಂ ಅರ್ಥ ಇದಂ ಶಾಸ್ತ್ರಂ ಯದಿ ಜಾನಾತಿ ಆತ್ಮತತ್ವಂ ಜಾನಾತಿ ಇತ್ಯರ್ಥಃ ಏವಂಚ ಆತ್ಮಜ್ಞಾನೋತ್ಪತ್ತಿ ಹೇತುಭೂತಮಿದಂ ಪ್ರಕರಣಂ ಆಗಮ ಪ್ರಕರಣಂ ಯಸ್ಯ ದ್ವೈತ ಪ್ರಪಂಚಸ್ಯ ಉಪಶಮೇ ಅದ್ವೈತ ಪ್ರತಿಪತ್ತಿಃ ರಜ್ಜ್ವಾಮಿವ ಸರ್ಪಾದಿ ವಿಕಲ್ಪೋಪಶಮನೆ ರಜ್ಜು ತತ್ವ ಪ್ರತಿಪತ್ತಿಃ ದ್ವೈತ ಪ್ರಪಂಚಸ್ಯ ಉಪಶಮೇ ದ್ವೈತ ಪ್ರಪಂಚಃ ಯಃ ಭಾಸತೆ ಅಜ್ಞಾನ ವಿಜೃಂಭಿತಃ ಅಯಂ ದ್ವೈತ ಪ್ರಪಂಚಃ ಅಜ್ಞಾನ ವಿಜೃಂಭಿತಸ್ಯ ದ್ವೈತ ಪ್ರಪಂಚಸ್ಯ ಉಪಶಮಃ ಕದಾ ಭವತಿ ಅಜ್ಞಾನ ನಿವೃತ್ತ್ಯನಂತರಂ ಉಪಶಮಃ ಭವತಿ ಅಜ್ಞಾನ ನಿವೃತ್ತಿಃ ಕದಾ ಭವತಿ ಜ್ಞಾನೋತ್ಪತ್ತೌ ಅರ್ಥ ಜ್ಞಾನೋತ್ಪತ್ತಿ ಸಮನಂತರ ಕ್ಷಣೆ ದ್ವೈತ ಪ್ರಪಂಚಸ್ಯ ಉಪಶಮೋ ಭವತಿ ಅತಃ ರಜ್ಜ್ವಾಮಿವ ಸರ್ಪಾದಿ ವಿಕಲ್ಪೋಪಶಮನೆ ಶಮೇ ರಜ್ಜು ತತ್ವ ಪ್ರತಿಪತ್ತಿಃ ಯಥಾ ರಜ್ಜುಂ ದೃಷ್ಟ್ವಾ ರಜ್ಜುರ್ನಾಮ ಪಾಶಃ ತಾದೃಶ ಮಧ್ಯೆ ಮಾರ್ಗಂ ಪತಿತಾ ಕಾಚಿದ್ ರಜ್ಜುಃ ಮಂದಾಂಧಕಾರೆ ಗಚ್ಚತಃ ಪುರುಷಸ್ಯ ಕದಾಚಿತ್ ರಜ್ಜುಃ ಅಹಿಬುದ್ಧಿಂ ಜನಯತಿ ಸರ್ಪಬುದ್ಧಿಂ ಜನಯತಿ ಪರಂತು ಕ್ಷಣಾಭ್ಯಂತರೆ ನಾಯಮಹಿ ರಜ್ಜುರೇವ ಇತ್ಯೇವಂ ಜ್ಞಾನಂ ಯದಾ ಭವತಿ ಸರ್ಪೋಪಶಮೆ ದ್ವೈತಸ್ಯ ಉಪಶಮೆ ತತ್ರ ಕಿಂ ಭವತಿ ಇತ್ಯುಕ್ತೌ ರಜ್ಜ್ವಾಮಿವ ಸರ್ಪಾದಿ ವಿಕಲ್ಪೋಪಶಮೆ ರಜ್ಜ್ವಾಂ ಕಲ್ಪಿತಃ ಸರ್ಪಃ ಉಪಶಾಂತಃ ಬಾಧಜ್ಞಾನಾನಂತರಂ ನಾಯಂ ಸರ್ಪಃ ಅಪಿತು ರಜ್ಜುಃ ಇತಿ ಬಾಧಕಜ್ಞಾನೋತ್ಪರಂ ರಜ್ಜುತತ್ವಮೇವ ಪ್ರತಿಪದ್ಯತೆ ಏವಂ ವಿಕಲ್ಪೋಪಶಮನೆ ಉಪಶಮೆ ರಜ್ಜುತತ್ವ ಪ್ರತಿಪತ್ತಿಃ ಯಥಾ ತದ್ವತ್ ತಸ್ಯ ದ್ವೈತಸ್ಯ ಉಪಶಮೆ ಸತಿ ಆತ್ಮತತ್ವ ಪ್ರತಿಪತ್ತಿಃ ಇತಿ ಪರಂ ಆತ್ಮತತ್ವಸ್ಯ ಪ್ರತಿಪತ್ತ್ಯರ್ಥಂ ಸತ್ಯಂ ದ್ವೈತ ಪ್ರಪಂಚಸ್ಯ ಉಪಶಮಃ ಕಥಂ ಭವತಿ ಭೋಃ ಯದಿ ವೈ ದ್ವೈತಂ ಸತ್ಯಂ ಚೇತ್ ಸತ್ಯಸ್ಯ ದ್ವೈತಸ್ಯ ನಿವೃತ್ತಿರ್ನ ಕದಾಪಿ ಭವೇತ್ ಕುತಃ ಸತ್ಯಂ ಸತ್ಯಂ ಇತ್ಯಸ್ಯ ಕೋರ್ಥಃ ತ್ರಿಕಾಲ ಅಬಾಧಿತತ್ವಮೇವ ನ ಕದಾಪಿ ಅಭಾವ ಪ್ರತಿಯೋಗಿತ್ವಂ ಆಗಚ್ಚತಿ ಇದಾನಿಂ ಕಥಯತಿ ತಸ್ಯ ದ್ವೈತಸ್ಯ ಹೇತುತಃ ವೈತಥ್ಯ ಪ್ರತಿಪಾದನಾಯ ದ್ವಿತೀಯಂ ಪ್ರಕರಣಂ ಹೇತುತಃ ಯುಕ್ತಿತಃ ವೈತಥ್ಯ ಪ್ರತಿಪಾದನಾಯ ದ್ವೈತ ಪ್ರಪಂಚಃ ಯಃ ಭಾಸತೆ ಸಹ ಸರ್ವೋಪಿ ಮಿಥ್ಯಾ ಇತಿ ತಸ್ಯ ವೈತಥ್ಯಂ ವೈತಥ್ಯಂ ನಾಮ ವಿತಥಸ್ಯ ಭಾವಃ ವೈತಥ್ಯಂ ತಾದೃಶ ವೈತಥ್ಯಂ ನಾಮ ಮಿಥ್ಯಾತ್ವಂ ತಾದೃಶ ಮಿಥ್ಯಾತ್ವಂ ಹೇತುತಃ ಯುಕ್ತಿತಃ ಪ್ರತಿಪಾದ್ಯತೆ ತತ್ ಪ್ರತಿಪಾದನಾಯ ದ್ವಿತೀಯಂ ಪ್ರಕರಣಂ ಅತ್ರ ವೈತಥ್ಯ ಪ್ರಕರಣಂ ಅತ್ರ ಚತ್ವಾರಿ ಪ್ರಕರಣಾನಿ ಪ್ರಥಮಂ ಪ್ರಕರಣಂ ಆಗಮ ಪ್ರಕರಣಂ ದ್ವಿತೀಯಂ ವೈತಥ್ಯ ಪ್ರಕರಣಂ ತೃತೀಯಂ ಅದ್ವೈತ ಪ್ರಕರಣಂ ಚತುರ್ಥಂ ಅಲಾತ ಶಾಂತಿ ಪ್ರಕರಣಂ ಇತಿ ಪ್ರಕರಣ ಚತುಷ್ಟಯ ಘಟಿತಮಿದಂ ಅತ್ರ ಅದ್ವೈತಸ್ಯ ವೈತಥ್ಯ ಪ್ರಸಂಗ ಪ್ರಾಪ್ತೌ ಯುಕ್ತಿತಃ ತಥಾತ್ವದರ್ಶನಾಯ ತೃತೀಯಂ ಪ್ರಕರಣಂ ದ್ವೈತಸ್ಯ ಮಿಥ್ಯಾತ್ವಂ ಪ್ರತಿಪಾದ್ಯತೆ ದ್ವಿತೀಯೇನ ಪ್ರಕರಣೇನ ಇತಿ ತರ್ಹಿ ದ್ವೈತಸ್ಯ ಯಥಾ ಮಿಥ್ಯಾತ್ವಂ ತದ್ವದೇವ ಅದ್ವೈತಸ್ಯಾಪಿ ಮಿಥ್ಯಾತ್ವಂ ಕುತೋ ನ ಸ್ಯಾತ್ ಇತಿ ಯದಿ ಶಂಕಾ ಅದ್ವೈತಸ್ಯ ಮಿಥ್ಯಾತ್ವಂ ನಾಸ್ತಿ ತಾದೃಶ ವೈತಥ್ಯಂ ನಾಸ್ತಿ ಇತಿ ಆಶಂಕಿತುಃ ಆಶಂಕಾಯಾಃ ನಿವೃತ್ತ್ಯರ್ಥಂ ಯುಕ್ತಿತಃ ತಥಾತ್ವದರ್ಶನಾಯ ಅದ್ವೈತಸ್ಯ ಮಿಥ್ಯಾತ್ವಂ ನಾಸ್ತಿ ಇತ್ಯತ್ರ ಯುಕ್ತ್ಯಾದಿ ಪ್ರದರ್ಶನಾಯ ತೃತೀಯಂ ಪ್ರಕರಣಂ ಭವತಿ ಅದ್ವೈತಂ ಪ್ರಕರಣಂ ಅದ್ವೈತಸ್ಯ ತಥಾತ್ವ ಪ್ರತಿಪತ್ತಿ ಪ್ರತಿಪಕ್ಷಭೂತಾನಿ ಯಾನಿ ವಾದಾಂತರಾಣಿ ಅವೈದಿಕಾನಿ ತೇಷಾಂ ಅನ್ಯೋನ್ಯ ವಿರೋಧಿತ್ವಾತ್ ತತ್ವಾರ್ಥತ್ವೇನ ತರುಪಪತ್ತಿಭಿರೇವ ನಿರಾಕರಣಾಯ ಚತುರ್ಥಂ ಪ್ರಕರಣಂ
अनन्तरम् अलातशान्तिप्रकरणम्। अलातः इत्युक्तौ काष्ठस्य खण्डः यः भवति, काष्ठस्य खण्डे अग्निसम्पर्कः क्रियते। कञ्चित् कालानन्तरं काष्ठखण्डस्य अग्रभागे ज्वलितः काष्ठः अंगाररूपतां प्राप्नोति। यदा अंगाररूपतां प्राप्नोति सः काष्ठखण्डः कदाचित् हस्ते गृहीत्वा वेगेन भ्रामयति चेत्, वेगेन भ्रमणं यदा क्रियते तदा किञ्चित् चक्रमिव भाति। वस्तुतः चक्रमस्ति वा? चक्रमिव भाति। तादृशभ्रमणं यदा स्थगितं भवति चक्रं न दृश्यते। अर्थात् भ्रमणेन चक्रभ्रान्तिरस्ति। तादृशभ्रमणस्य यदा उपशमनं चक्रं न दृश्यते। एवम् अलातशान्तिप्रकरणे अत्र किमुच्यते? अद्वैतस्यापि तादृशमिथ्यात्वं स्यात् इति शङ्कां निराकृत्य अद्वैतं यदा स्थापितं भवति तदुपरि यदि वादान्तराणि इतरदार्शनिकाः यदि स्वस्ववादानुसारेण अद्वैतप्रतिपक्षभूताः ये उत्तिष्ठन्ति तादृश अवैदिकानि मतानि वादान्तराणि तेषां तावत् निराकरणाय कथं निराकरणं क्रियते? तेषां परस्परविरोधः। अयं वादः तेन वादेन विरुध्यते, सः वादः वादान्तरेण विरुध्यते इति परस्परं वादान्तरेण विरुध्यमानत्वात् तेषां परस्परं विरुद्धत्वादेव अप्रामाण्यम् इति कृत्वा तदुपपत्तिभिरेव, वादान्तर्गत उपपत्तिभिः युक्तिभिरेव तानि वादान्तराणि तत्र निष्प्रमाणकानि इत्येतत् प्रदर्शयितुं चतुर्थं प्रकरणम् अलातशान्तिप्रकरणम् इति प्रकरणचतुष्टयस्य संग्रहः भगवत्पादैः भाष्ये संगृहीतः। प्रकृते प्रथमतः माण्डुक्योपनिषदः योऽयं प्रथमो मन्त्रः ओङ्कारनिर्णय कथं पुनरोङ्कारनिर्णयः आत्मतत्त्वप्रतिपत्त्युपायत्वं प्रतिपद्यते। आत्मतत्त्वस्य प्रतिपत्तये उपायरूपेण ओङ्कारनिर्णयः उच्यते। कथम् ओङ्कारनिर्णयः? ओङ्कारज्ञानम् आत्मतत्त्वप्रतिपत्तिसाधनं कथं भवति इति प्रथमतः शङ्कायां तत्र उच्यते। ओमित्येतत् एतदालम्बनं श्रेष्ठमेतदालम्बनं परम् एतदालम्बनं ज्ञात्वा इति अन्यत्र श्रूयते। एतद्वै सत्यकाम परापरञ्च ओङ्कारः इति अन्यत्र श्रूयते। ओमित्यात्मानं युञ्जीत इति अन्यत्र श्रूयते। ओमिति ब्रह्म इति तैत्तिरीये श्रूयते। ओङ्कार एवेदं सर्वम् इत्येतदपि इदं सर्वमपि ओङ्कार एव। इदं सर्वं परिदृश्यमानं नामरूपात्मकं जगत् ओङ्कार एव इति ओङ्कारः एव सर्वम् इत्युच्यते। ओङ्कारस्य अयं सार्वात्म्यभावः अथवा इदं सार्वात्म्यं यद्रूपं तत् कथम् इति विवेक्तव्यं किल। अतः तत्तावत् प्रतिपाद्यते। रज्ज्वादिरिव सर्पादिविकल्पस्य आस्पदो अद्वयः आत्मा परमार्थतः सन् प्राणादिविकल्पस्य आस्पदः यथा तथा सर्वोऽपि वाक्प्रपञ्चः प्राणाद्यात्म विकल्पविषयः ओङ्कार एव। कथमित्युक्तौ आरोप्यस्य अधिष्ठानं किञ्चिदपेक्षते। यत्किमपि यत्र क्वचित् आरोप्यते चेत् आरोपस्य किञ्चित् अधिष्ठानम् आवश्यकम्। इदानीं रज्ज्वादिरिव सर्पादिविकल्पस्य आस्पदः। रज्ज्वादिः सर्पादिविकल्पस्य आस्पदः अर्थात् रज्ज्वां सर्पः आरोप्यते। आरोपः
यः भवति सर्पस्य आरोपः, आरोपस्य अधिष्ठानं भवति रज्जुः। यदि तत्र रज्जुर्न स्यात् सर्पस्य आरोपोऽपि न स्यात्। अर्थात् आरोपार्थम् अधिष्ठानं किञ्चित् अपेक्षते। अयं समग्रः प्रपञ्चः द्वैतप्रपञ्चः आरोपरूपेण आरोपितत्वरूपेण यदभिधीयते, आरोपस्य अधिष्ठानं किम् इति शङ्कायां सर्पादिविकल्पस्य आस्पदः रज्ज्वादिरिव अयम् आत्मा आस्पदः अद्वयः परमार्थतः सन्। परमात्मा अर्थात् आत्मा एव सर्वस्यापि द्वैतस्य आरोपस्य आस्पदः आश्रयः अधिष्ठानम्। कथं? प्राणादिविकल्पस्य आस्पदः। आत्मनि किं तत्र आरोप्यते? आत्मनि प्राणादिविकल्पः। अयं प्राणः, अयं जीवः, अयं कर्ता, अयं भोक्ता, अयं सुखी, अयं दुःखी, अयं संसारी इत्यादिरूपेण सर्वस्यापि भेदस्य आरोपस्य आस्पदः भवति। यथा तथा सर्वोऽपि एवमेव आत्मनि यथा आरोपः क्रियते आत्मसादृश्यम् ओङ्कारे अभिधीयते। ओङ्कारेऽपि समग्रोऽयं वाक्प्रपञ्चः प्राणाद्यात्मविकल्पविषयः ओङ्कार एव। सर्वोऽयं वाक्प्रपञ्चः प्राणाद्यात्मकविकल्पविषयः भेदरूपेण यद्यदृश्यते वाक्प्रपञ्चः सः सर्वोऽपि ओङ्कार एव। ओङ्कारे एव सर्वोऽपि वाक्प्रपञ्चः कल्पितः इत्यर्थः। अर्थात् ओङ्कारस्य समग्रवाक्प्रपञ्चं प्रति अधिष्ठानत्वम्। ओङ्कारे सर्वं कल्पितं। स च आत्मस्वरूपमेव। स च ओङ्कारः आत्मस्वरूपमेव इत्युच्यते। न ज्ञायते। एवमुच्यते चेत् कस्यापि बुद्धौ न प्रविशति। ओङ्कार एव आत्मा। आत्मनि सर्वमपि कल्प्यते। ओङ्कारे सर्वोऽपि वाक्प्रपञ्चः कल्प्यते। सः ओङ्कार एव आत्मा। आत्मस्वरूपमेव अयम् ओङ्कारः। कुतः? तदभिधायकत्वात्। ओङ्कारस्य आत्मवाचकत्वम् इत्युच्यते। परञ्चापरञ्च ब्रह्म यदोङ्कारः इति श्रुतौ उच्यते। परब्रह्मवाचकरूपेणापि ओङ्कारः, अपरब्रह्मवाचकरूपेणापि ओङ्कारः अभिधीयते। तदभिधायकत्वात् अर्थात् आत्माभिधायकत्वात् ब्रह्माभिधायकत्वात् अयम् ओङ्कार एव। ओङ्कारविकारशब्दाभिधेयश्च सर्वः प्राणादिः आत्मविकल्पः अभिधानं व्यतिरेकेण नास्ति। ओङ्कारविकारशब्दाभिधेयश्च सर्वोऽपि अभिधेयः। अभिधेयः नाम विषयः यः भवति ओङ्कारस्य एव विकारः। ओङ्कारविकाररूपेणैव भवति। ओङ्कारस्य विकारः सर्वोऽपि शब्दः। तादृशसर्वशब्द अभिधेयत्वेन सर्वोऽपि प्रपञ्चः। प्रपञ्चः अभिधेयः, तद्वाचकः शब्दः, स च शब्दः ओङ्कारविकारः। तदुच्यते ओङ्कारविकारशब्दाभिधेयश्च सर्वः। कथं? प्राणादिः। प्राणादिरेव सर्वः आत्मविकल्पः। कुतः? ओङ्कारविकारत्वात्। ओङ्कारस्य आत्मरूपत्वात् ओङ्कारः एव। कुतः? अभिधानव्यतिरेकेण नास्ति। अभिधानं नाम शब्दः, अभिधेयो नाम विषयः। विषयः शब्दा अथवा शब्दार्थौ इति स्वीक्रियताम्। अभिधानव्यतिरेकेण शब्दव्यतिरेकेण अर्थो नास्ति। कश्चन लोके अर्थः अस्ति, तद्वाचकशब्दः नास्ति इति उच्यते वा? यः कोऽपि अर्थः अस्ति तस्य वाचकशब्दः वर्तते एव। एवम् अभिधानं व्यतिरेकेण नास्ति। अर्थात् अभिधानं व्यतिरेकेण नास्ति इत्यस्य कोऽर्थः? केवलं कार्यस्य पृथक् सत्ता नाङ्गीक्रियते इत्यर्थः।
पृथक् सत्ता नाङ्गीक्रियते इत्युक्तौ कारणसत्तैव कार्यसत्ता, कारणसत्तातिरिक्तसत्ताकत्वं कार्यस्य नाङ्गीक्रियते। समग्रोऽयं प्रपञ्चः ब्रह्मा भिन्नः। कुतः? ब्रह्मणः कारणत्वात्। कारणं व्यतिरेकेण कार्यस्य नास्तित्वमेव। तदेव तदनन्यत्वाधिकरणे, तदनन्यत्वमारम्भणशब्दादिभ्यः इत्यस्मिन् अधिकरणे कार्यकारणयोः अनन्यत्वं तावत् प्रसाधितम्। कारणं व्यतिरेकेण कार्यस्य सत्ता नास्ति। कार्ये या सत्ता भवति कारणगतसत्तैव कार्ये भासते। इदानीम् ओङ्कारः एव इदं सर्वम् इति कथनेन नामरूपात्मकमिदं जगत् कार्यात्मकं यद्वर्तते ओङ्कारस्यैव कार्यम्। ओङ्कारः नाम समग्रस्यापि वाक्प्रपञ्चस्य मूलम् इत्युच्यते। वाक्प्रपञ्चो नाम वाग् नाम शब्दः, शब्दस्य मूलं भवति ओङ्कारः। ओङ्कार अव्यतिरिक्तत्वमेव प्रपञ्चस्य वक्तव्यम्। अभिधानव्यतिरेकेण अभिधेयं किमपि नास्ति, केवलम् अभिधानमेव। कुतः? प्राणादिः आत्मविकल्पः अभिधानं व्यतिरेकेण नास्ति। तदेव छान्दोग्ये उच्यते वाचारम्भणं विकारो नामधेयम्। विकारः विकारः इति यद्वर्तते, विकार इति केवलं नामधेयमात्रं, विकारमात्रं, वाचा एव अभिधीयते, वस्तुतः नास्ति, परमार्थतो नास्ति। तदस्य इदं वाचा तन्त्या नामभिः दामभिः सर्वं सितं सर्वं हि इदं नामनि इत्यादि श्रुतिभ्यश्च एवमेव अभिधीयते। तस्मात् योऽयं शब्दः वर्तते, शब्दः वस्तुतः एवमुच्यते विमतः शब्दः स्वव्यतिरिक्त अभिधेयशून्यः। कुतः? शब्दत्वात्, शशविषाणादि शब्दवत्। अर्थात् स्वव्यतिरिक्त अभिधेयशून्यः, शब्दस्य शब्दातिरिक्त विषय शून्यवत्वमेव। शब्दातिरिक्त विषयः वस्तुतो नास्ति, शब्द एव केवलं, शब्दमात्रं। वाचारम्भणं विकारो नामधेयं, नामधेयमात्रम् इति एवमुच्यते। अतः तदस्य इदं वाचा तन्त्या नामभिः दामभिः सर्वं सितं सर्वं हि इदं नामनि इत्यादि श्रुतिभ्यः। अतः आह अतः कारणात् एवम् अभिधीयते तदिदं विकारजातस्य अस्य ब्रह्मणः सम्बन्धी वाचा सामान्यरूपया तन्त्या प्रसारित रज्जुतुल्यया सितं बद्धं भवति व्याप्तम् इत्यर्थः। अर्थात् शब्दसामान्येन अर्थसामान्यस्य व्याप्तावपि तत्र कथम् अर्थविशेषस्य शब्दविशेषव्याप्तिः इति चेत् तदेव उच्यते सर्वं नामभिः दामभिः सर्वं सितं व्याप्तं सर्वं हि इदं नामनि। अर्थात् शब्दविशेषैः दामभिः दामस्थानीयैः विशेषरूपमपि इदम् अर्थजातं व्याप्तं। दामस्थानीयैः इदं व्याप्तं सितं बद्धं व्याप्तम् इत्यर्थः। कुतः? नाम्ना नीयते व्यवहारं प्राप्यते इति नामनि, नामनि इत्युच्यते। एवमेव सर्वस्यापि वाङ्मात्रत्वमेव तदेव उच्यते। अतः आह ओमित्येतदक्षरमिदं सर्वम्, इदं सर्वमपि ओमित्येतदक्षरम् ओङ्कारः एव। इदं सर्वं परिदृश्यमानं जगत् ओङ्कार एव। अर्थात् वाच्यं सर्वं सर्वमपि ओङ्कारमात्रम्, वाच्यं सर्वमपि ओङ्कार एव। वाचकरूपेण ओङ्कारः अस्ति, ओङ्कार अतिरिक्तरूपेण वाच्यमिति नास्ति। यदिदमर्थजातम् अभिधेयभूतं तस्य अभिधान अव्यतिरेक। अभिधानं नाम शब्दः, अभिधेयो नाम अर्थः। यद् अभिधीयते येन सः अभिधानम्।
यच्च अभिधीयते येन तद अभिधेयं यच्च अभिधीयते नामरूपात्मकं जगद अभिधीयते येन शब्देन शब्दः अभिधानम् अभिधेयम् अर्थः तदुच्यते अर्थजातम् अभिधेयभूतं तस्य अभिधान अव्यतिरेकात् अभिधानस्य अव्यतिरेकः अभिधेयः सर्वोऽपि अभिधान अव्यतिरेकः तच्च अभिधानम् ओंकार अव्यतिरेकः अर्थ तदभिन्नाभिन्नस्य तदभिन्नत्वनियमा सः तदभिन्नः सः एतदभिन्नः इत्युक्तौ सः एतदभिन्नः भवति यथा अभिधेयं सर्वमपि अभिधान अभिन्नम् अभिधानं ओंकार अभिन्नम् अतः अभिधेयं सर्वमपि ओंकाराभिन्नम् इत्येवम् अभिधानस्य च ओंकार अव्यतिरेकात् ओंकार एव इदं सर्वं परञ्च ब्रह्म अभिधान अभिधेय उपायपूर्वकमेव गम्यते इति ओंकार एव परं ब्रह्म कथं तर्हि इत्युक्तौ परब्रह्मणः ज्ञानार्थम् ओंकारः प्रतीकरूपेण अथवा साधनरूपेण उपयुज्यते इति कृत्वा परब्रह्मणः अपि अभिधान अभिधेय उपायपूर्वकमेव परं ब्रह्म अभिधीयते केन अभिधीयते किमपि अभिधानम् आवश्यकम् अभिधेयं सर्वमपि अभिधान अभिन्नं चेत् परं ब्रह्म यदि अभिधेयं भवेत् तदभिधायकः ओंकारश्चेत् ओंकारस्य परब्रह्मणश्च अभेदः पुनः तदभिधायकत्वात् अभिधान अभिधेय उपायपूर्वकमेव अर्थात् अभिधानम् अभिधेयः इत्येवं तत्र भेदं प्रकल्प्य इदम् अभिधास्यति इदम् अभिधेयं भवति इदम् अभिधेयम् इदम् अभिधानम् इति विभागं प्रकल्प्य इदम् अभिधेयं ब्रह्म अभिधेयं चेत् तदभिधायकः ओंकारः इति अभिधायकत्वेन ओंकारं स्वीकृत्य उपायरूपेण उपायपूर्वकमेव गम्यते इति ओंकार एव परं ब्रह्मापि ओंकार एव तस्यैतस्य परापरब्रह्मरूपस्य अक्षरस्य ओमित्येतस्य उपव्याख्यानं तस्यैतस्य परापरब्रह्मरूपस्य एतादृश परं ब्रह्म वा भवतु अपरं ब्रह्म वा भवतु उभयोरपि परापरब्रह्मणोः प्रतीकरूपेण ओंकारः अथवा वाचकरूपेण ओंकारः इति तस्यैतस्य परापरब्रह्मरूपस्य अक्षरस्य ओमित्येतस्य उपव्याख्यानम् एवञ्च ओंकारः परापरब्रह्मरूपः वर्तते तस्य उपव्याख्यानं व्याख्यानं क्रियते कुतः ब्रह्म प्रतिपत्त्युपायत्वात् ब्रह्म समीपतया विस्पष्टं प्रकथनम् उपव्याख्यानं प्रस्तुतं वेदितव्यमिति वाक्यशेषः ब्रह्म प्रतिपत्त्युपायत्वात् ब्रह्म प्रतिपत्तिं प्रति ओंकार निर्णयात्मकं ज्ञानं साधनं भवति अर्थात् ब्रह्मज्ञानार्थम् ओंकारज्ञानं साधनं भवति अतः ब्रह्म प्रतिपत्त्युपायत्वात् ब्रह्म समीपतया विस्पष्टं प्रकथनम् उपव्याख्यानं व्याख्यानम् इति अलम् उपव्याख्यानम् इति व्याख्याने उप इति योजनं किं सूचयति इत्युक्तौ ब्रह्म समीपतया विस्पष्टम् अत्यन्तं ब्रह्म समीपे गत्वा इदं कथे ब्रह्म समीपे गत्वा ब्रह्म कुत्रापि वर्तते तत्समीपं गत्वा इति नार्थः यस्य व्याख्यानेन ब्रह्मणः स्वरूपं विस्पष्टं भवेत् तादृश व्याख्यानमेव समीपतया व्याख्यानं विस्पष्टं प्रकथनम् उपव्याख्यानं तदिदानीं प्रस्तुतं वेदितव्यम् अयं तत्र ओंकारः यः वर्तते तस्य व्याख्यानं ब्रह्म गन्तुम् इदं साधनं स्पष्टरूपेण ओंकारज्ञानेन ब्रह्मज्ञानं प्राप्तुम् इदं साधनं भवति भूतं भवद्भविष्यदिति कालत्रय परिच्छेद्यं यत् तदपि ओंकार एव उक्तन्यायतः सर्वम् ओंकारः इति कथनेन
भूतभविष्यद्वर्तमानकालत्रयसम्बन्धी नाम कालपरिच्छेद्यं यत्किमपि लोके वस्तु उपलभ्यते केनचित् कालेन सम्बद्धमेव भवति। यदि वा वर्तमानकालेन सम्बद्धं, यदि वा भूतकालेन सम्बद्धं, यदि वा भाविकालेन सम्बद्धं, कालेन असम्बद्धः पदार्थः लोके कोऽपि नास्ति। अर्थात् कालत्रयपरिच्छेद्यं यद्यद्वर्तते तत्सर्वमपि ओङ्कार एव। उक्तन्यायतः, उक्तन्यायानुसारेण इत्युक्तौ अभिधान अभिधेयरूपेण योऽयं न्यायः उक्तः अभिधेयः प्रपञ्चः सर्वोऽपि अभिधान अव्यतिरिक्तः इति उच्यते। अभिधेयः सर्वोऽपि कालत्रयपरिच्छेद्यः सः सर्वोऽपि इदानीम् अभिधेयः सर्वोऽपि अभिधान अव्यतिरेकत्वात् अभिधेयः सर्वोऽपि कालत्रयपरिच्छेद्यः कालत्रयपरिच्छेद्यः सर्वोऽपि ओङ्कार एव उक्तन्यायतः। यच्चान्यत् त्रिकालातीतं कार्याधिगम्यं काल अपरिच्छेद्यम् अव्याकृतादि तदप्योङ्कार एव। यत्किमपि कालत्रय अतीतं भवति तदपि ओङ्कार एव। कालत्रयपरिच्छेद्यं कालत्रय अपरिच्छेद्यम् अर्थात् ब्रह्मरूपेणापि ओङ्कारः उच्यते, ब्रह्मभिन्नरूपेण प्रपञ्चात्मनापि विद्यमानमपि ओङ्कार एव इत्युच्यते। अतः परञ्चापरञ्च ब्रह्म यदोङ्कारः इति कालत्रयपरिच्छेद्यत्वं कालत्रय अपरिच्छेद्यत्वम् इति यद्वर्तते तदुभयमपि ओङ्कार एव इति ओङ्कारस्यैव माहात्म्यं सार्वात्म्यम् अत्र विस्पष्टम् उक्तं भवति।